प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। शब्दपुष्पैराचरामः शब्दपुष्पैराचरामः श्रीमतामभिनन्दनं। शब्दपुष्पैराचरामः श्रीमतामभिनन्दनं। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। कविकुलगुरुः महाकविः कालिदासः कविकुलशिरोमणिः वर्तते। सः नृपतेः विक्रमादित्यस्य सभायां विद्यमानेषु नवरत्नेषु एकतमः आसीत्। सः काളിमातुः भक्तः आसीत्। काളിमातुः प्रसादेन सः महाकविः अभवत् इति आख्यायिका प्रसिद्धा। कालिदासस्य साहित्यं प्रसिद्धं। तेन कुमारसम्भवं रघुवंशं च दे महाकाव्ये, ऋतुसंहारं मेघदूते इति दे खण्डकाव्ये, मालविकाग्निमित्र विक्रमोर्वशीय अभिज्ञानशाकुन्तलानि च त्रीणि नाटकानि विरचितानि। सः उपमालङ्काररचने निपुणः आसीत्। अतः उपमा कालिदासस्य इति उक्तिः प्रचलिता अभवत्। कालिदासस्य प्रतिभायाः काव्यप्रतिभायाः जगतः विशालज्ञानस्य च सम्यक् उदाहरणमस्ति रघुवंशः। एतत् काव्यं दिलीपातः 29 सूर्यवंशराजानाम् इतिहासः अस्ति। दिलीपपुत्रस्य रघुराजस्य यशः कारणात् अयं कुलः रघुवंशः इति प्रसिद्धः अस्ति। दिलीपः सूर्यवंशस्य नृपः। सः प्रजावत्सलः आसीत्। सुदक्षिणा तस्य पत्नी। सः बहुकालं पुत्ररहितः आसीत्। अतः दुःखितः अभवत्। दिलीपः सुदक्षिणया सह स्व आचार्यस्य वसिष्ठस्य निर्देशम् अनुसृत्य नन्दिनीं धेनुं 21 दिनानि सेवितवन्तौ। तदनन्तरं नन्दिन्याः वरप्रसादेन पुत्रः जातः। नृपः पुत्रस्य रघुः इति नामधेयं कृतवान्। अद्य वयम् अत्र कालिदासेन विरचितं रघुवंशम् इति महाकाव्यस्य एकनाट्यांशस्य प्रस्तुतिं कुर्मः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिबद्धये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वन्दे पार्वती परमेश्वरौ। दिलीपः पुत्ररहितः आसीत्। अतः सः दुःखितः अभवत्। दिलीपः तस्य आचार्यं वसिष्ठं द्रष्टुं चिन्तितवान्। सुदक्षिणासहितः वसिष्ठाश्रमं गतवान्। आचार्य प्रणामः। अहं बहु दुःखितः अस्मि। मया ज्ञात्वा किमपि पापं न कृतं, किन्तु कुतः मम सन्ततिः नास्ति? राजन्, त्वं कदाचित् स्वर्गं गतवान्। तत्र देवेन्द्रं सेवयित्वा प्रत्यागतवान्। तदा मार्गमध्ये कामधेनुः आसीत्। सा कल्पवृक्षस्य छायायाम् आसीत्। त्वं तां न दृष्टवान् न च नमस्कृतवान्।
कामधेनुः कुपिता भूत्वा शापं दत्तवती। अतः तव सन्ततिः नास्ति। तस्याः सन्ततिं पूजय, तदा तव सन्ततिः भविष्यति। कुतः शापवाक्यं मया न श्रुतम्? तत्र गङ्गाप्रवाहः आसीत्, अतः तत् न श्रुतम्। इदानीं किं करोमि? आश्रमे कामधेनोः पुत्री नन्दिनी अस्ति, तां पूजय, वन्यजीवनं च आचर, अनुग्रहः भविष्यति। अस्तु आचार्य। आर्ये, आचार्यः वसिष्ठः राजवैभवं त्यक्त्वा आश्रमे वासं कृत्वा नन्दिन्याः सेवां कर्तुम् उक्तवान्। तस्याः अनुग्रहेण अस्माकं सन्तानभाग्यं भविष्यति। अस्तु श्रीमन्, विलम्बं विना पर्णशालां गच्छावः। भद्रे, अहं मम राज्यभारं सचिवेषु निक्षिप्य शीघ्रम् आगच्छामि। आर्ये सुदक्षिणे, अद्य आरभ्य पर्णशालायां वासं, कुशानां शयनं च करणीयम्। तत्र राजभोगं राजतल्पं च न भविष्यति। अहं सन्तानभाग्याय सर्वराज्यसुखं त्यक्तुं सन्नद्धा अस्मि। अहं सन्तोषेण धेनुपालनं करिष्यामि। राजन्, भवान् सुदक्षिणया सह नन्दिनीधेनोः पूजां कुर्वन्तु। अथ प्रजानामधिपप्रभाते जाया प्रतिग्राहितगन्धमाल्या वनाय पीतप्रतिबद्धवत्सा यशोधनो धेनुर्मृषेर्मुमोचा। सुदक्षिणे, अहं वत्सस्य क्षीरपानानन्तरं तं बद्ध्वा चरणार्थम् अरण्यं गच्छन्तीं धेनुम् अनुगच्छामि। गोमातः, स्वादिष्टं तृणं खादतु। भवत्याः शरीरे स्थितान् दंशान् दूरीकरोमि, कण्डूयिनं च दूरीकरोमि। भवती यत्र गन्तुमिच्छति तत्रैव गच्छतु, अहं मातरम् अनुगच्छामि। मरुत्प्रयुक्ताश्च मरुत्सखाभं तमच्यमारादभिवर्तमानम् अवाकिरण्बाललता प्रसूनैः आचारलाचैरिव पौरकन्याः। भगवन्, 21 दिनानि व्यतीतानि। चिन्ता मास्तु भद्रे, फलप्राप्तिः अवश्यं भविष्यति। 22तमे दिने एका घटना अभवत्। अहम् अद्य दिलीपस्य भावं परिशीतुम् इच्छामि। गङ्गाप्रपाते यत्र बहूनि तृणानि सन्ति तादृशमेकं महागह्वरम् अहं प्रविश्यामि। पर्वतस्य सौन्दर्यम् अतिरमणीयम्, वायुः अपि अतिसुगन्धपूर्णः शीतलः च अस्ति। सुन्दराणि पुष्पाणि सन्ति।
हा, सिंहस्य गर्जनं, नन्दिन्याः अपि आक्रन्दनं श्रूयते. किम् अभवत्? हे मृगेन्द्र, धेनुं त्यजतु, नो चेत् अहं त्वां मारयिष्यामि. ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्य जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः. धिं माम्, अहं निषङ्गात् बाणं स्वीकर्तुम् अशक्तः. इदानीं किम् अभवत्? मम करः तत्रैव स्थगितः. कथम् अहं धेनुं रक्षयिष्यामि? तमार्यगृह्यं निगृहीतधेनुः मनुष्यवाचामनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगादसिंहः. कैलासगौरं वृषमारुरुक्षो पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्ते कुम्भोदरं नाम निकुम्भमित्रम्. भूपाल, श्रमः मास्तु. तव सर्वम् अस्त्रं शस्त्रं च व्यर्थं भवति. अहं शिवस्य सेवकः. मम नामधेयं कुम्भोदरः. अहं न सामान्यः सिंहः. अहं शिवकिङ्करस्य निकुम्भस्य मित्रं. यदा ईश्वरः वृषभवाहनम् आरोढुम् इच्छति तदा मम पृष्ठस्योपरि पादं निक्षिप्य ततः आरोहति. एवं मम पृष्ठं पवित्रमेव. राजन्, समीपे देवदारुवृक्षं पश्यति खलु? पार्वती प्रीतिपूर्वकं तं वर्धितवती. वृक्षस्य रक्षणार्थं पार्वती मां नियुक्तवती. अतः यद्यपि अहं शिवस्य किङ्करः तथापि सिंहवेषेण अत्र अस्मि. अत्र आगतः प्राणी मम आहारः. अतः धेनुं न त्यजामि. कण्डूयमानेन कटं कदाचित् मन्यद्वीपेनोन्मथिता त्वगस्य अथैनमद्रे स्तनया शुशोच सेनान्यमालीठमिवासुरास्त्रैः. एकदा वनगजः अत्र आगत्य अस्मिन् वृक्षे कण्डूयनम् आरब्धवान्. तदा वृक्षस्य त्वक् निर्मुक्ता. अस्य वृक्षस्य विषये पार्वत्याः बहु प्रीतिः. अतः सा तथा शोकं प्रकटितवती यथा राक्षसानां बाणैः पीडितं स्वपुत्रं षण्मुखं दृष्ट्वा शोकतप्ता आसीत्. परमेश्वरेणैव इयं गौः प्रेषिता. अतः मां मारयितुं तव प्रयत्नः व्यर्थः एव. अहम् अपि शिवपूजकः. शिवः गौरवार्हः. मम आचार्यः वसिष्ठः. तस्य धेनुः एव धनम्. अतः प्रार्थनां करोमि, मम देहं खाद, धेनुं त्यज. राजन्, निस्सङ्कोचः त्वम् आश्रमं निवर्तस्व. अहं गुरुधनं नाशितवान् इति विचारः मास्तु. यतो हि रक्षणीयं वस्तु शस्त्रेणापि यदा रक्षितुम् असाध्यं तदा शस्त्रधारी अपि किं वा करोति. त्वया शिष्यभक्तिः सम्यक् एव अस्ति. अत्र गुरोः अपि न सन्देहः. अतः आश्रमं गच्छ. यदि क्षुधायाः शान्तये
इयं धेनुः त्वया गृहीता तर्हि मां भक्षयित्वा क्षुधायाः शमनं कुरु। अस्याः धेनोः वत्सः बालः, सः आश्रमे मातुः प्रतीक्षां करोति, अतः इमां विसृज मामेव भक्षय। अथान्धकारं गिरिगह्वराणां द्रंष्ट्रामयूखैः शकलानि कुर्वन् भूयस्व भूतेश्वर पार्श्ववर्ती किञ्चिद्विहस्यार्थपतिं भभाषे। राजन्, त्वं जगत्प्रभुः, नूतनं वयः, सुन्दरं शरीरं, राज्यं प्रभुत्वं सर्वम् अल्पस्य कारणेन त्यक्तुम् इच्छसि किम्? अतः त्वं विचारमूढः। हे प्रजानाथ, तव भूतदया योग्या, किन्तु त्वं शरीरं त्यक्तुमिच्छसि। यदि जीवसि सर्वाः प्रजाः रक्षिता भवन्ति। स्वकीयप्राणैः एकस्याः धेनोः रक्षणम् उचितम् उत जीवता त्वया कोटिशः जनानां रक्षणम् उचितम्? अत्र युक्तं किं? त्वमेव चिन्तय। मनुष्यदेवा, भवान् मम रक्षणं न करोति वा? अहं बहु पीडिता अस्मि। हे मृगराजा, यदि अहं धेनुरक्षणं न करोमि तर्हि मम जीवनम् एव व्यर्थम्। त्वमपि पराधीनः खलु? त्वं वृक्षस्य रक्षणं करोषि। यदि वृक्षः नष्टः भवति तर्हि ईश्वरं कथं पश्यसि? अतः मम शरीरं समर्पयामि। त्वं माम् आहाररूपेण स्वीकुरु। इमां धेनुं परित्यज। यद्येवं भवति तर्हि त्वया आहारोऽपि लब्धः भवेत्। मुनेः होमसाधनं धेनुरपि रक्षिता भवेत्। अतः मां स्वीकृत्य गां परित्यज। तथास्तु। तथेति गामुक्तवते दिलीपः सद्य प्रतिष्ठम्ब विमुक्तबाहुः स न्यस्तशस्त्रो हरये स्वदेहम् उपानयत्पिण्डमिवामिषस्य। अहो, मम बाहुबन्धः शिथिलः अभवत्। अहं स्वकीयं शस्त्रम् अधः स्थापयित्वा स्वस्य शरीरं सिंहाय समर्पयामि। मम शरीरं केवलं मांसपिण्डम् इति विचिन्त्य निर्ममबुद्ध्या अर्पणं करोमि। यदा सिंहस्य आक्रमणं निरीक्ष्य राजा दिलीपः अवाङ्मुखः भूत्वा स्थितः आसीत्। तदा तस्य शिरसः उपरि विद्याधराः पुष्पवृष्टिम् अमुञ्चन्। वत्सा, उत्तिष्ठ। अम्बा, आश्चर्यम्! अत्र सिंहः नास्ति। सः कुत्र गतवान्? दुग्धं श्रावयन्ती नन्दिनी माता एव अत्र अस्ति। राजन्, मया परीक्षा कृता। सिंहः मायानिर्मितः, न वात्सवः। भगवान् वसिष्ठः माम् अतिशयेन अनुग्रहितवान् अस्ति। तस्य अनुग्रहः अस्ति इति कारणतः साक्षात् यमोऽपि मां हन्तुम् असमर्थः। एते प्राणिनः किं वा कर्तुं शक्नुयुः? पुत्रा, तव सेवया अहं प्रसन्ना। वरं पृच्छ। यथा अहं शीतदायिनी अस्मि तथैव प्रसन्ना अहं
अपेक्षितं वस्तु अपि दातुं समर्था अपि। अहं कामदुघा अस्मि, अतः वरं स्वीकुरु। हे मातः, वंशोद्धारार्थं सुदक्षिणायां सन्तानम् इच्छामि। वत्सा, तथास्तु। मदीयं क्षीरं पर्णानां पात्रे दुग्ध्वा ततः पिब। मातः, होमार्थं तव क्षीरस्य उपयोगः भवति। वत्सोऽपि क्षीरं पिबति। ततः अहं शेषं क्षीरम् आचार्यस्य वसिष्ठस्य अनुमतिं प्राप्य पास्यामि। अस्तु पुत्रा, यशस्वी भव। आवाम् आश्रमं प्रत्यागच्छाव। सुदक्षिणाम् आचार्यं वसिष्ठं च वृत्तान्तं निवेदयामि। अद्य अग्निहोत्रविधिः समाप्तः। नन्दिन्याः वत्सोऽपि क्षीरं पीतवान्। हे राजन्, अवशिष्टं क्षीरं भवान् पिबतु। क्षीरम् अतीव स्वच्छं श्वेतं च अस्ति। कीर्तिः एव शरीरं धृत्वा समागता इव भासते। इदं क्षीरम् अहं सन्तोषेण पिबामि। राज्ञे स्वस्ति। इदानीं राजधानीं प्रति गच्छन्तु। अस्तु आचार्य। हे सुदक्षिणे, धेनुम्, आचार्यं, गुरुपत्नीम् अरुन्धतीं च प्रदक्षिणीकृत्य नगरं प्रति गच्छाव। प्रणामः गुरुवर्य, प्रणामः गुरुमातः, प्रणामः गोमातः। आवाम् एतावत् कालं बहु सन्तोषम् अनुभूतवन्तौ। आचार्य, मातः, इदानीं भवद्भ्याम् अनुग्रहेण नगरं प्रति गन्तुम् अनुमतिम् इच्छावः। तथास्तु। सन्तानभाग्यं शीघ्रं प्राप्नोतु। पत्नीसहितः प्राप्तवरः राजा राजधानीं प्राप्तवान्। सर्वे जनाः सन्तुष्टाः अभवन्। दिलीपः पुनरपि राज्यभारं स्वीकृतवान्। किञ्चित् कालानन्तरं पत्नी सुदक्षिणा गर्भं कृतवती। शुभे मुहूर्ते मुनीनाम् आशीर्वादेन धेनोर्वरेण च पुत्रं प्रसूतवती। अहो पार्थिव, भवतः अर्भकस्य जन्म शुभमुहूर्ते अभवत्। अस्य बालकस्य अध्ययनानन्तरं सः महतीम् उन्नतिं प्राप्य अयं बालकः सर्वान् शत्रून् संहृत्य च अग्रे गमिष्यति। यस्मिन् शब्दे सर्वेषु कार्येषु उन्नतिः प्राप्स्यति इति अर्थः भवति, तं रघुः इति नाम्ना अहं मम आत्मसम्भवार्भकस्य नामकरणं करोमि। श्रुतस्य यायादयमन्दमर्भकः तथा परेषां युधि चेदि पार्थिवः अवेक्ष्य धातोर्गमनार्थमर्थविच्चकार नाम्ना रघुमात्मसम्भवम् रघुमात्मसम्भवम्।
सर्वेषां स्वस्तिर्भवतु सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु सर्वेषां मङ्गलं भवतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।